ीदभगवन्ब्रह्मन् सर्वमन्त्रज्ञ नारदा सौदर्शनन्तु कवचं ब्रूहि ब्रूहितत्वतः नारद उवाच शृणु द्विजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनन्तु कवचं दृष्ट्या दृष्टार्थसाधकम् कवचस्यास्य ऋषिर्ब्रह्मा चन्दोनुस्तुक्तदा स्मृतं सुदर्शनमहाविष्णुर्देवता सम्प्रचक्षति राम् बीजं सिक्ति रद्रोक्ता क्रीं क्रों कीलकमिष्यते। शिरः सुदर्शन ललाटं चक्रनायकः ग्राणं पातु महाद्यैत्य विपुरव्यातु दृशौ ममा सहस्रारश्रुतिं पातु, पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रं जिह्वां विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्धौ दिव्यायुधेश्वरः भुजो मे पातु विजयीकरौ कैटभनाशनः षट्कोणसंस्थितः पातु हृदयं धामा मामकम् मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलम् सर्वयुधमयः पातु कटिं श्रोणिं महाज्योतिः सोमसूर्याग्निनयनः ऊरू पातु च मामकौ गुह्यं पातु महामायो जानुनीतु, तु जगत्पतिः जङ्घे पातु मामजस्रम् अहिर्बुज्ञः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरन्ययः सकलायुधसम्पूर्णः निखिलान्यं सुदर्शनः य इदं कवचं द्यूयं परमानन्ददायिनम् सौदर्शनमिदं यो वै सदा शुद्धपटिर्नरः तस्या करस्ता भवति ध्रुवम् कूष्मण्डा चण्डभूताद्याः ये च दुष्टा ग्रहा स्मृताः पलायन्ते निशञ्जिताः प्रभावतः कुष्टापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्ते तन्मनिद्रां पानात्सप्तदिनावधि अनेकमन्त्रितामुप्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहयेत्रिजगन्नरः अनेकमन्त्रितामुज्ञां तुलसीमूलासंस्थिताम् ललाटे तिलकं कृत्वा मोहये त्रिजगन्नरः वर्मणोस्य प्रभावेन सर्वान् कामानवाप्नुयात् वर्मणोस्य प्रभावेन सर्वान् का भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारदा सौदर्शनन्तु कवचं पवित्रं ब्रूहितत्वतः नारद उवाच शृणु द्विजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनन्तु कवचं दृष्ट्या दृष्टार्थसाधकम् कवचस्यास्य ऋषिर्ब्रह्मा चन्दोनुस्तु तदा स्मृतं सुदर्शनमहाविष्णुर्देवता सम्प्रचक्षति रां बीजं सिक्ति रद्रोक्ता क्रीं क्रों कीलकमिष्यति शिरः पातु ललाटं चक्रनायकः ग्राणं पातु महाद्यैत्य त्रिपुरव्यातु दृशौ ममा सहस्रारश्रुतिं पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रं जिह्वां विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्धौ दिव्यायुधेश्वरः भुजो मे पातु विजयीकरौ कैटभनाशनः षट्कोणसंस्थितः पातु हृदयं धामा मामकम् मज्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलं सर्वयुधमयः पातु कटिं श्रोणीं महाद्योतिः सोमसूर्याग्निनयनः ऊरू पातु च मामकौ गुह्यं पातु महामायो जानुनी तु जगत्पतिः जङ्घे पातु मामजस्रम् अहिर्बुज्ञः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरन्ययः सकलायुधसम्पूर्णः निखिलान्यं सुदर्शनः य इदं कवचं द्यूयं परमानन्ददायिनं सौदर्शनमिदं यो वै सदा शुद्धः पटि नरः तस्यार्थसिद्धिविपुला करस्ता भवति ध्रुवम् कूष्मण्डाचण्डभूताद्याः ये च दुष्टाः ग्रहा स्मृताः पलायन्ते निशञ्जिताः पर्मणोश्य प्रभावतः कुष्टापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्ते तन्मनिद्रां पानात्सप्तदिनावधि अनेकमन्त्रितामुख्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहयेत्रिजगन्नरः अनेकमन्त्रितामुख्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहये त्रिजगन्नरः वर्मणोस्य प्रभावेन सर्वान् कामानवाप्नुयात् वर्मणोस्य प्रभावेन सर्वान् कामानवाप्नुयात् ब्रह्मन् सर्वा सौदर्शनन्तु कवचं पवित्रं ब्रूहितत्वतः नारदमुवाच शृणुष्येहा द्विजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनन्तु कवचं दृष्ट्या दृष्टार्थसाधकम् कवचस्यास्य ऋषिर्ब्रह्मा चन्दो तदा स्मृतं सुदर्शनमहाविष्णुर्देवता सम्प्रचक्षते राम् बीजं सिक्ति रद्रोक्ता क्रीं क्रूं कीलकमिष्यते शिरः पातु ललाटं चक्रनायकः घ्राणं पातु महाद्यैत्य विपुरव्यातु दृशौ मम सहस्रारः श्रुतिं पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रं जिह्वां विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्धौ दिव्यायुधेश्वरः भुजौ मे पातु विजयीकरौ कैटभनाशनः षट्कोणसंस्थितः पातु हृदयं धामा मामकम् मज्जं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलं सर्वयुधमयः पातु कटिं श्रोणीं महाज्योतिः सोमसूर्याग्निनयनः ऊरू पातु च मामकौ गुह्यं पातु महामायो जानुनी तु जगत्पतिः जङ्घे पातु मामजस्रम् अहिर्बुज्ञः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरन्ययः सकलायुधसम्पूर्णः निखिलान्यं सुदर्शनः य इदं कवचं दूयं परमानन्ददायिनम् सौदर्शनमिदं यो वै सदा शुद्धपटे नरः तस्यात्सिद्धिविपुला करस्ता भवति ध्रुवम् कूष्मण्डा चण्डभूताद्याः ये च दुष्टा ग्रहास्मृताः पलायन्ते निशञ्जिताः पर्मणोश्च प्रभावतः कुष्टापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्ते तन्मनित्राः पानात् सप्तदिनावधि अनेकमन्त्रितामुख्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहयित्रिजगन्नरः अनेकमन्त्रितामुख्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहये त्रिजगन्नरः वर्मणोस्य प्रभावेन सर्वान् कामानवाप्नुयात् वर्मणोस्य प्रभावेन सर्वान् कामानवाप्नुयात् त्रिसीदभगवन् ब्रह्मन् सर्वमन्त्रज्ञदा सौदर्शनन्तु कवचं पवित्रं ब्रूहितत्वतः नारद उवाच शृणुष्येहा द्विजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनन्तु कवचं दृष्ट्या दृष्टार्थसाधकम् कवचस्यास्य ऋषिर्ब्रह्मा चन्दोनुस्तुक्तदा स्मृतं सुदर्शनमहाविष्णुर्देवता सम्प्रचक्षते राम् बीजं सिक्ति रद्रोक्ता ह्रीं क्रूं कीलकमिष्यते। शिरः पातु ललाटं चक्रनायकः प्राणं पातु महाद्यैत्य त्रिपुरव्यातु दृशौ ममा सहस्रारश्रुतिं पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रं जिह्वां विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्धौ दिव्यायुधेश्वरः भुजौ मे पातु विजयीकरौ कैटभनाशनः षट्कोणसंस्थितः पातु हृदयं धामा मामकम् मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलं पातु कटिं श्रोणीं महाज्योतिः सोमसूर्याग्निनयनः ऊरू च मामकौ गुह्यं पातु महामायो जानुनी जगत्पतिः जङ्घे पातु मामजस्रम् अहिर्बुज्ञः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरन्ययः सकलायुधसम्पूर्णः निखिलान्यं सुदर्शनः य इदं कवचं दूयं परमानन्ददायिनं सौदर्शनमिदं यो वै सदा शुद्धपटे नरः तस्यात्सिद्धिविपुला करस्ता भवति ध्रुवम् चण्डभूताद्याः ये च दुष्टा ग्रहास्मृताः पलायन्ते निशञ्जिताः पर्मणोश्च प्रभावतः कुष्टापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्ते तन्मनित्रा पानात् सप्तदिनावधि अनेकमन्त्रितामुख्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहयित्रिजगन्नरः अनेकमन्त्रितामुख्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहये त्रिजगन्नरः वर्मणोस्य प्रभावेन सर्वान् कामान वाप्नुयात् वर्मणोस्य प्रभावेन सर्वान् कामानवाप्नुयात् प्रसीदभगवन् ब्रह्मन् सर्वमन्त्रज्ञ सौदर्शनं तु कवचं पवित्रं ब्रूहि ब्रूहितत्वतः नारदमुवाच शृणुष्येहा द्विजश्रेष्ठ पवित्रं परमाद्भुतं तु कवचं दृष्ट्या दृष्टार्थसाधकम् कवचस्यास्य ऋषिर्ब्रह्मा चन्दो तदा स्मृतं सुदर्शनमहाविष्णुर्देवता सम्प्रचक्षति राम् बीजं शक्ति रद्रोक्ता क्रीं क्रों कीलकमिष्यते शिरः सुदर्शन पातु ललाटं चक्रनायकः ्राणं पातु महाद्यैत्य त्रिपुरव्यातु दृशौ ममा सहस्रारः पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रं जिह्वां विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्धौ दिव्यायुधेश्वरः भुजोमे मे पातु विजयीकरौ कैटभनाशनः षट्कोणसंस्थितः पातु हृदयं धामा मामगम् मज्जं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलं सर्वयुधमयः पातु कटिं श्रोणीं महाद्योतिः सोमसूर्याग्निनयनः ऊरू च मामकौ गुह्यं पातु महामायो जानुनी तु जगत्पतिः जङ्घे पातु मामजस्रम् अहिर्बुज्ञः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरन्ययः सकलायुधसम्पूर्णः निखिलान्यं सुदर्शनः य इदं कवचं दूयम् परमानन्ददायिनम् सौदर्शनमिदं यो वै सदा शुद्धपटे नरः तस्यात्सिद्धिविपुला करस्ता भवति ध्रुवम् कूष्मण्डाचण्डभूताद्याः ये च दुष्टा ग्रहास्मृताः पलायन्ते निशञ्जिताः पर्मणोश्च प्रभावतः कुष्टापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्ते तन्मनिद्राम् पानात् सप्तदिनावधि अनेकमन्त्रितामुख्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहयित्रिजगन्नरः अनेकमन्त्रितामुज्ञां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहये त्रिजगन्नरः वर्मणोस्य प्रभावेन सर्वान् कामानवाप्नुयात् वर्मणोस्य प्रभावेन सर्वान् कामानवाप्नुयात् इति श्रीभृगुसंहितोक्तश्रीसुदर्शनकवचं सम्पूर्णम्